नमोऽस्तु रामाय स लक्ष्मणाय देवे च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। द्वादशः सर्गः। हनुमद्विषादः। सतस्य मध्ये भवनस्य मारुतिः। सतस्य मध्ये भवनस्य मारुतिः। लतागृहांश्चित्रगृहान् निशागृहान्। जगाम सीतां प्रतिदर्शनोत्सुको। न चैव तां पश्यति चारुदर्शनाम्। सतस्य मध्ये भवनस्य मारुतिः। लतागृहान् चित्रगृहान् निशागृहान्। जगाम सीतां प्रतिदर्शनोत्सुको। न चैव तां पश्यति चारुदर्शनाम्। सचिन्तयामास ततो महाकपिः। प्रियामपश्यन् रघुनन्दनस्य ताम्। ध्रुवं न सीता ध्रियते यथा न मे। ध्रुवं न सीता ध्रियते यथा न मे। विचिन्वतो दर्शनमेति मैथिली। सचिन्तयामास ततो महाकपिः। प्रियामपश्यन् रघुनन्दनस्य ताम्। ध्रुवं न सीता ध्रियते यथा न मे। विचिन्वतो दर्शनमेति मैथिली। सा राक्षसानां प्रवरेण जानकी। स्वशील संरक्षक तत्परा सती। अनेन नूनं प्रतिदुष्टकर्मणा। हता भवेदार्यपथे वरे स्थिता। सा राक्षसानां प्रवरेण जानकी। स्वशील संरक्षक तत्परा सती। अनेन नूनं प्रतिदुष्टकर्मणा। हता भवेदार्यपथे वरे स्थिता। विरूपरूपा विकृता विवर्चसो। महानना दीर्घविरूपदर्शनाः।
महानना दीर्घविरूपदर्शनाः महानना दीर्घविरूपदर्शनाः समीक्ष्य सा राक्षसराजयोषितो समीक्ष्य सा राक्षसराजयोषितो समीक्ष्य सा राक्षसराजयोषितो समीक्ष्य सा राक्षसराजयोषितो भयाद्विनष्टा जनकेश्वरात्मजा भयाद्विनष्टा जनकेश्वरात्मजा भयाद्विनष्टा जनकेश्वरात्मजा भयाद्विनष्टा जनकेश्वरात्मजा विरूपरूपा विकृता विवर्चसो महानना दीर्घविरूपदर्शनाः समीक्ष्य सा राक्षसराजयोषितो भयाद्विनष्टा जनकेश्वरात्मजा सीतामदृष्ट्वा ह्यनवाप्य पौरुषम् सीतामदृष्ट्वा ह्यनवाप्य पौरुषम् सीतामदृष्ट्वा ह्यनवाप्य पौरुषम् सीतामदृष्ट्वा ह्यनवाप्य पौरुषम् विहृत्य कालं सह वानरैश्चिरम् विहृत्य कालं सह वानरैश्चिरम् विहृत्य कालं सह वानरैश्चिरम् विहृत्य कालं सह वानरैश्चिरम् न मेऽस्ति सुग्रीवसमीपगागतिः न मेऽस्ति सुग्रीवसमीपगागतिः न मेऽस्ति सुग्रीवसमीपगागतिः न मेऽस्ति सुग्रीवसमीपगागतिः सुतीक्ष्णदण्डो बलवांश्च वानरः सुतीक्ष्णदण्डो बलवांश्च वानरः सुतीक्ष्णदण्डो बलवांश्च वानरः सुतीक्ष्णदण्डो बलवांश्च वानरः सीतामदृष्ट्वा ह्यनवाप्य पौरुषम् विहृत्य कालं सह वानरैश्चिरम् न मेऽस्ति सुग्रीवसमीपगागतिः सुतीक्ष्णदण्डो बलवांश्च वानरः दृष्टमन्तः पुरं सर्वम् दृष्टमन्तं पुरं सर्वम् दृष्टा रावणयोषितः दृष्टा रावणयोषितः दृष्टमन्तः पुरं सर्वम् दृष्टमन्तं पुरं सर्वम् दृष्टा रावणयोषितः दृष्टा रावणयोषितः न सीता दृश्यते साध्वी न सीता दृश्यते साध्वी वृथा जातो मम श्रमः वृथा जातो मम श्रमः न सीता दृश्यते साध्वी न सीता दृश्यते साध्वी वृथा जातो मम श्रमः वृथा जातो मम श्रमः दृष्टमन्तः पुरं सर्वम् दृष्टा रावणयोषितः न सीता दृश्यते साध्वी वृथा जातो मम श्रमः किं नु मां वानरा सर्वे किं नु मां वानरा सर्वे गतं वक्ष्यन्ति सङ्गताः गतं वक्ष्यन्ति सङ्गताः किं नु मां वानरा सर्वे किं नु मां वानरा सर्वे गतं वक्ष्यन्ति सङ्गताः गतं वक्ष्यन्ति सङ्गताः गत्वा तत्र त्वया वीर गत्वा तत्र त्वया वीर किं कृतं तद्वदस्व नः किं कृतं तद्वदस्व नः गत्वा तत्र त्वया वीर गत्वा तत्र त्वया वीर किं कृतं तद्वदस्व नः किं कृतं तद्वदस्व नः किं नु मां वानरा सर्वे गतं वक्ष्यन्ति सङ्गताः गत्वा तत्र त्वया वीर किं कृतं तद्वदस्व नः अदृष्ट्वा किं प्रवक्ष्यामि अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजाम् तामहं जनकात्मजाम् अदृष्ट्वा किं प्रवक्ष्यामि अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजाम् तामहं जनकात्मजाम् ध्रुवं प्रायमुपैष्यन्ति ध्रुवं प्रायमुपैष्यन्ति कालस्य व्यतिवर्तने कालस्य व्यतिवर्तने ध्रुवं प्रायमुपैष्यन्ति ध्रुवं प्रायमुपैष्यन्ति कालस्य व्यतिवर्तने कालस्य व्यतिवर्तने अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजाम् ध्रुवं प्रायमुपैष्यन्ति
कालस्य व्यतिवर्तने किं वा वक्ष्यति वृद्धश्च किं वा वक्ष्यति वृद्धश्च जाम्बवान् अंगदश्च सः जाम्बवान् अंगदश्च सः किं वा वक्ष्यति वृद्धश्च किं वा वक्ष्यति वृद्धश्च जाम्बवान् अंगदश्च सः जाम्बवान् अंगदश्च सः गतं पारं समुद्रस्य गतं पारं समुद्रस्य वानराश्च समागताः वानराश्च समागताः गतं पारं समुद्रस्य गतं पारं समुद्रस्य वानराश्च समागताः वानराश्च समागताः किं वा वक्ष्यति वृद्धश्च जाम्बवानङ्गदश्च सः गतं पारं समुद्रस्य वानराश्च समागताः अनिर्वेदश्रियो मूलम् अनिर्वेदश्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदः परं सुखम् अनिर्वेदश्रियो मूलम् अनिर्वेदश्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदः परं सुखम् अनिर्वेदो हि सततम् अनिर्वेदो हि सततम् सर्वार्थेषु प्रवर्तकः सर्वार्थेषु प्रवर्तकः अनिर्वेदो हि सततम् अनिर्वेदो हि सततम् सर्वार्थेषु प्रवर्तकः सर्वार्थेषु प्रवर्तकः अनिर्वेदश्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदो हि सततम् सर्वार्थेषु प्रवर्तकः करोति सफलं जन्तोः करोति सफलं जन्तोः कर्म यत्तत् करोति सः कर्म यत्तत् करोति सः करोति सफलं जन्तोः करोति सफलं जन्तोः कर्म यत्तत् करोति सः कर्म यत्तत् करोति सः तस्मात् अनिर्वेदकरम् तस्मात् अनिर्वेदकरम् यत्नं चेष्टेऽहमुत्तमम् यत्नं चेष्टेऽहमुत्तमम् तस्मात् अनिर्वेदकरम् तस्मात् अनिर्वेदकरम् यत्नं चेष्टेऽहमुत्तमम् यत्नं चेष्टेऽहमुत्तमम् करोति सफलं जन्तोः कर्म यत्तत् करोति सः तस्मात् अनिर्वेदकरम् यत्नं चेष्टेऽहमुत्तमम् भूयस्तावद्विचेष्यामि भूयस्तावत् विचेष्यामि न यत्र विजयः कृतः न यत्र विजयः कृतः भूयस्तावद्विचेष्यामि भूयस्तावत् विचेष्यामि न यत्र विजयः कृतः न यत्र विजयः कृतः अदृष्टांश्च विचेष्यामि अदृष्टांश्च विचेष्यामि देशान् रावणपालितान् देशान् रावणपालितान् अदृष्टांश्च विचेष्यामि अदृष्टांश्च विचेष्यामि देशान् रावणपालितान् देशान् रावणपालितान् भूयस्तावत् विचेष्यामि न यत्र विजयः कृतः अदृष्टांश्च विचेष्यामि देशान् रावणपालितान् आपानशाला विचिताः आपानशाला विजिताः तथा पुष्पगृहाणि च तथा पुष्पगृहाणि च आपानशाला विचिताः आपानशाला विजिताः तथा पुष्पगृहाणि च तथा पुष्पगृहाणि च चित्रशालाश्च विचिता चित्रशालाश्च विजिता भूय क्रीडागृहाणि च भूय क्रीडागृहाणि च चित्रशालाश्च विचिता चित्रशालाश्च विजिता भूय क्रीडागृहाणि च भूय क्रीडागृहाणि च चित्रशालाश्च विचिता चित्रशालाश्च विजिता भूय क्रीडागृहाणि च भूय क्रीडागृहाणि च आपानशाला विचिताः तथा पुष्पगृहाणि च चित्रशालाश्च विचिता
भूय क्रीडागृहाणि च निष्कुटान्तररथ्याश्च निष्कुटान्तररथ्याश्च विमानानि च सर्वशः विमानानि च सर्वशः निष्कुटान्तररथ्याश्च निष्कुटान्तररथ्याश्च विमानानि च सर्वशः विमानानि च सर्वशः इति सञ्चिन्त्य भूयोऽपि इति सञ्चिन्त्य भूयोऽपि विचेतुमुपचक्रमे विचेतुमुपचक्रमे इति सञ्चिन्त्य भूयोऽपि इति सञ्चिन्त्य भूयोऽपि विचेतुमुपचक्रमे विचेतुमुपचक्रमे निष्कुटान्तररथ्याश्च विमानानि च सर्वशः इति सञ्चिन्त्य भूयोऽपि विचेतुमुपचक्रमे भूमिगृहांश्चैत्यगृहान् भूमिगृहांश्चैत्यगृहान् गृहाति गृहकानपि गृहाति गृहकानपि भूमिगृहांश्चैत्यगृहान् भूमिगृहांश्चैत्यगृहान् गृहाति गृहकानपि गृहाति गृहकानपि उत्पतन्निष्पतंश्चापि उत्पतन्निष्पतंश्चापि तिष्ठन् गच्छन् पुनः पुनः तिष्ठन् गच्छन् पुनः पुनः उत्पतन्निष्पतंश्चापि उत्पतन्निष्पतंश्चापि तिष्ठन् गच्छन् पुनः पुनः तिष्ठन् गच्छन् पुनः पुनः भूमिगृहांश्चैत्यगृहान् गृहाति गृहकानपि उत्पतन्निष्पतंश्चापि तिष्ठन् गच्छन् पुनः पुनः अपावृण्वंश्च द्वाराणि अपावृण्वंश्च द्वाराणि कपाटान्यवघाटयन् कपाटान्यवघाटयन् अपावृण्वंश्च द्वाराणि अपावृण्वंश्च द्वाराणि कपाटान्यवघाटयन् कपाटान्यवघाटयन् प्रविशन्निष्पतंश्चापि प्रविशन्निष्पतंश्चापि प्रपतन् उत्पतन्नपि प्रपतन्मुत्पतन्नपि प्रविशन्निष्पतंश्चापि प्रविशन्निष्पतंश्चापि प्रपतन् उत्पतन्नपि प्रपतन्मुत्पतन्नपि अपावृण्वंश्च द्वाराणि कपाटान्यवघाटयन् प्रविशन्निष्पतंश्चापि प्रपतन्मुत्पतन्नपि सर्वमप्यवकाशं स सर्वमप्यवकाशं स विचचार महाकपिः विचचार महाकपिः सर्वमप्यवकाशं स सर्वमप्यवकाशं स विचचार महाकपिः विचचार महाकपिः चतुरङ्गुलमात्रोऽपि चतुरङ्गुलमात्रोऽपि नावकाशः स विद्यते नावकाशः स विद्यते चतुरङ्गुलमात्रोऽपि चतुरङ्गुलमात्रोऽपि नावकाशः स विद्यते नावकाशः स विद्यते सर्वमप्यवकाशं स विचचार महाकपिः चतुरङ्गुलमात्रोऽपि नावकाशः स विद्यते रावणान्तःपुरे तस्मिन् रावणान्तःपुरे तस्मिन् यं कपिर्न जगामसः यं कपिर्न जगामसः रावणान्तःपुरे तस्मिन् रावणान्तःपुरे तस्मिन् यं कपिर्न जगामसः यं कपिर्न जगामसः प्राकारान्तररथ्याश्च प्राकारान्तररथ्याश्च वेदिकाश्चैत्यसंश्रयाः वेदिकाश्चैत्यसंश्रयाः प्राकारान्तररथ्याश्च प्राकारान्तररथ्याश्च वेदिकाश्चैत्यसंश्रयाः वेदिकाश्चैत्यसंश्रयाः रावणान्तःपुरे तस्मिन् यं कपिर्न जगामसः प्राकारान्तररथ्याश्च वेदिकाश्चैत्यसंश्रयाः दीर्घिका पुष्परिण्यश्च दीर्घिका पुष्करिण्यश्च सर्वं तेनावलोकितम् सर्वं तेनावलोकितम् दीर्घिका पुष्करिण्यश्च दीर्घिका पुष्करिण्यश्च सर्वं तेनावलोकितम् सर्वं तेनावलोकितम् राक्षस्यो विविधाकार राक्षस्यो विविधाकार
विविधाकारा विरूपा विकृतास्तदा विरूपा विकृतास्तदा राक्षस्यो विविधाकारा राक्षस्यो विविधाकारा विरूपा विकृतास्तदा विरूपा विकृतास्तदा दीर्घिका पुष्करिण्यश्च सर्वं तेनावलोकितम् राक्षस्यो विविधाकारा विरूपा विकृतास्तदा दृष्टा हनुमता तत्र दृष्टा हनुमता तत्र न तु सा जनकात्मजा न तु सा जनकात्मजा दृष्टा हनुमता तत्र दृष्टा हनुमता तत्र न तु सा जनकात्मजा न तु सा जनकात्मजा रूपेण प्रतिमालोके रूपेण प्रतिमालोके वरा विद्याधरस्त्रियः वरा विद्याधरस्त्रियः रूपेण प्रतिमालोके रूपेण प्रतिमालोके वरा विद्याधरस्त्रियः वरा विद्याधरस्त्रियः दृष्टा हनुमता तत्र न तु सा जनकात्मजा रूपेण प्रतिमालोके वरा विद्याधरस्त्रियः दृष्टा हनुमता तत्र दृष्टा हनुमता तत्र न तु राघवनन्दिनी न तु राघवनन्दिनी दृष्टा हनुमता तत्र दृष्टा हनुमता तत्र न तु राघवनन्दिनी न तु राघवनन्दिनी नागकन्या वरारोहाः नागकन्या वरारोहाः पूर्णचन्द्रनिभाननाः पूर्णचन्द्रनिबाणनाः नागकन्या वरारोहाः नागकन्या वरारोहाः पूर्णचन्द्रनिभाननाः पूर्णचन्द्रनिबाणनाः दृष्टा हनुमता तत्र न तु राघवनन्दिनी नागकन्या वरारोहाः पूर्णचन्द्रनिबाणनाः दृष्टा हनुमता तत्र दृष्टा हनुमता तत्र न तु सीता सुमध्यमा न तु सीता सुमध्यमा दृष्टा हनुमता तत्र दृष्टा हनुमता तत्र न तु सीता सुमध्यमा न तु सीता सुमध्यमा प्रमथ्य राक्षसेन्द्रेण प्रमथ्य राक्षसेन्द्रेण नागकन्या बलाधृताः नागकन्या बलाधृताः प्रमथ्य राक्षसेन्द्रेण प्रमथ्य राक्षसेन्द्रेण नागकन्या बलाधृताः नागकन्या बलाधृताः दृष्टा हनुमता तत्र न तु सीता सुमध्यमा प्रमथ्य राक्षसेन्द्रेण नागकन्या बलाधृताः दृष्टा हनुमता तत्र दृष्टा हनुमता तत्र न सा जनकनन्दिनी न सा जनकनन्दिनी दृष्टा हनुमता तत्र दृष्टा हनुमता तत्र न सा जनकनन्दिनी न सा जनकनन्दिनी सोपश्यंस्ता महाबाहुः सोपश्यं सा महाबाहुः पश्यंश्चान्या वरस्त्रियः पश्यंश्चान्या वरस्त्रियः सोपश्यंस्ता महाबाहुः सोपश्यं सा महाबाहुः पश्यंश्चान्या वरस्त्रियः पश्यंश्चान्या वरस्त्रियः दृष्टा हनुमता तत्र न सा जनकनन्दिनी सोपश्यं सा महाबाहुः पश्यंश्चान्या वरस्त्रियः विशसादमुहुर्धीमान् विशसादमुहुर्धीमान् हनुमान् मारुतात्मजः हनुमान् मारुतात्मजः विशसादमुहुर्धीमान् विशसादमुहुर्धीमान् हनुमान् मारुतात्मजः हनुमान् मारुतात्मजः उद्योगं वानरेन्द्राणाम् उद्योगं वानरेन्द्राणाम् प्लवनं सागरस्य च प्लवनं सागरस्य च उद्योगं वानरेन्द्राणाम् उद्योगं वानरेन्द्राणाम् प्लवनं सागरस्य च प्लवनं सागरस्य च विशसादमुहुर्धीमान् हनुमान् मारुतात्मजः उद्योगं वानरेन्द्राणाम्
प्लवनं सागरस्य च व्यर्थं वीक्ष्यानिलसुतः व्यर्थं वीक्ष्यानिलसुतः चिन्तां पुनरुपागमत् चिन्तां पुनरुपागमत् व्यर्थं वीक्ष्यानिलसुतः व्यर्थं वीक्ष्यानिलसुतः चिन्तां पुनरुपागमत् चिन्तां पुनरुपागमत् अवतीर्य विमाना च अवतीर्य विमाना च हनुमान् मारुतात्मजः हनुमान् मारुतात्मजः अवतीर्य विमाना च अवतीर्य विमाना च हनुमान् मारुतात्मजः हनुमान् मारुतात्मजः चिन्ताम् उपजगामाथ चिन्तामुपजगामाथ शोकोपहत चेतनः शोकोपहत चेतनः चिन्तामुपजगामाथ चिन्तामुपजगामाथ शोकोपहत चेतनः शोकोपहत चेतनः व्यर्थं वीक्ष्यानिलसुतः चिन्तां पुनरुपागमत् अवतीर्य विमाना च हनुमान् मारुतात्मजः चिन्तामुपजगामाथ शोकोपहत चेतनः इत्यार्षे श्रीमद् रामायणे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे हनुमद्विषादो नाम द्वादशः सर्गः जानकीकान्तस्मरणम् जय राम राम आञ्जनेयमूर्तिकी जय।